ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्त्रीप्रत्ययप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र 11 पाठः गतपाठः प्रवृत्तः। अस्मिन् 11 पाठे तत्र सर्वादौ उदीचामातस्थाने यगपूर्वायाः इति सूत्रगतः विशेषः अस्माभिः पठितः। अस्मिन् सूत्रे अस्य सूत्रस्य अर्थः दृष्टः। यकपूर्वस्य स्त्रीप्रत्यय आकारस्य स्थाने यः अकारः तस्य कात् पूर्वस्य इद्वा स्यात् आपि परे इति अर्थः दृष्टः। ततः तत्र केणः इति सूत्रेण आर्याक इत्यत्र ह्रस्वः भवति। तादृशस्य आर्य इत्यत्र टापः स्थाने लब्धस्य ह्रस्वस्य अ इत्यस्य विकल्पेन इत्वं भवति। अतः आर्यक आर्यिका इति रूपद्वयं सिद्धं भवति इति अस्माभिः तत्र पठितम्। उदाहरणमेतद् दृष्टम्। इति यपूर्वस्य अकारस्य उदाहरणं दृष्टम्। इदानीं कपूर्वस्य उदाहरणं ततः परम् अस्माभिः दृष्टं चटकका चटकिका। तत्र चटका शब्दात् क प्रत्ययः भवति, अतः केणः इत्यनेन ह्रस्वः भवति। तदनन्तरम् आतः किम् इति तत्र दलप्रयोजनं पृष्टं। नाम आकारस्य स्थाने एव भवति, अन्यस्य तु न भवति। अतः साङ्काश्ये भव साङ्काशिका इत्यत्र आतः सकाशात् लब्धः अकारः न भवति। नाम आतः स्थाने लब्धः यः अकारः तस्य स्थाने एव भवति। साङ्काश्यका इत्यत्र तु यकारात् परतः यः अकारः सः अकारः आतः स्थाने आदेशभूतः न भवति। नाम आकारस्य स्थाने लब्धः न भवति सः इति कृत्वा तत्र अयं नाम इदम् इत्वविकल्पोऽपि न भवति। अतः नित्यतैव इत्वं भवति। अतः साङ्काशिका इति रूपं भवति इति अस्माभिः गतपाठे विस्तरेण साधितं। तदनन्तरं यकः इति कुतः उच्यते इत्युक्तं नाम यकारात् परतः सः अवर्णः अपेक्षितः यः आतः स्थाने आगतः भवति, अथवा ककारात् परतः सः अवर्णः अपेक्षितः यः आतः स्थाने आगतः भवति। यथा आर्यका आर्तिका चटकका चटकिका इत्यादौ अस्माभिः दृष्टमेव। अतः तत्र प्रत्युदाहृतम् अश्विका इति। अत्र अश्वका इत्यवस्थायां यः अश्व इत्यत्र वकारात् परतः अकारः आतः स्थाने आगतः भवति, तस्मात् पूर्वं यकारः नास्ति, ककारः नास्ति। अतः इत्वविकल्पः अपि न भवति, नित्यतैव इत्वं भवति इति भावः। तदनन्तरं स्त्रीप्रत्यये इति किम् इति कुतः उक्तम् इत्यपि तत्र दृष्टम्। चेत् स्त्रीप्रत्ययभूतः यः आकारः तस्य स्थाने आगतः यः अकारः स एव अत्र स्वीक्रियते। तत्र शुभञ्यात् इति शुभञ्याः, अज्ञाताशुभञ्याः इति शुभञ्यिकाः इति उक्तं। तत्र धातौ विद्यमानः आकारः भवति। शुभञ्यात् इत्यत्र शुभञ्या इति शब्दे तस्य ह्रस्वः जायते, परन्तु सः टाब्रूपः आकारः नास्ति इति कृत्वा तस्य स्थाने आगतस्य केणः इत्यनेन ह्रस्वस्य इत्वविकल्पः न भवति। अतः शुभञ्यिका इत्येव रूपं, नाम नित्यतैव इत्वं भवति इति भावः। शुभञ्यिका इति रूपं तत्र भवति। तदनन्तरं तत्र
वार्तिकं पठितं धात्वन्तयकोस्तु नित्यम् इति। सुनायिका सुपाकिका इति रूपद्वयं तत्र दृष्टम्। तत्र धात्वन्तयकारककारयोः उपरि विद्यमानस्य अकारस्य नित्यमित्वं न तु विकल्पः। अतः सुनयिका सुपाकिका इति रूपद्वयम् अस्माभिः तत्र साधितं। सुनया इत्यस्मात् कः प्रत्ययः भवति, अत्रापि केणः इत्यनेन आकारस्य स्थाने अकारः लब्धः भवति। सर्वाणि निमित्तानि आसन् अत्र विकल्पेन ह्रस्वविधानाय उदीजामादस्थाने यकपूर्वायाः इत्येतस्य कृते, परन्तु धात्वन्तयकोः नाम धातोः अन्ते यदि यकारः अथवा ककारः वर्तते ततः परतः आतः स्थाने आगतः यः अकारः वर्तते तस्य अकारस्य स्थाने नित्यतया इत्वं भवति इति तत्र वार्तिकेन नियमः कृतः। तदनन्तरम् अस्माभिः सूत्रमारब्धं भस्त्रैषाजाज्ञाद्वा स्वानै पूर्वाणामपि इति। अत्र सूत्रस्य अर्थः दृष्टः। येषाम् अतः इद्वा स्यात्, नाम सूत्रे भस्त्रा एषा अजा ज्ञा द्वा स्वा एते ये षट् शब्दाः पठिताः वर्तन्ते, एतेषां षण्णामपि विकल्पेन इत्थं भवति इत्युक्तम्। येषाम् अतः एव विकल्पे तत्र उदाहरणानि तु यद्यपि अस्माभिः अग्रे द्रक्ष्यन्ते, परन्तु सैद्धान्तिकाः विचाराः इतः एव अत्र आरभ्यन्ते। तत्र एषका एषिका अजा अजिका ज्ञका ज्ञिका द्वके द्विके निस्वका निस्वकी निस्विका इत्यादीनि उदाहरणानि क्रमशः अग्रे अत्रैव सूत्रे व्याख्यास्यन्ते, परन्तु तेषाम् उदाहरणानाम् उपस्थापनात् पूर्वं क्रमशः एकैकमपि एतत् सूत्रसम्बद्धं सिद्धान्तं बोधयन् ग्रन्थकारः अग्रे गच्छन् अस्ति। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः अस्माभिः याः पठिताः, अन्ते च कश्चन पक्षः सिद्धान्तविशेषः च श्रुतः, तम् एकवारं पठामः, ततः अग्रिमे पाठे प्रवेक्ष्यामः। तत्र उक्तम् अत इद्वेति, नाम पूर्वसूत्रात् उदीचाङ्ग्रहणस्य प्रत्यस्थात् इति सूत्रात् इत्यस्य च अनुवृत्तेरिति भावः। ततः पक्षः आरब्धः। ननु अन्तरङ्गत्वात् तदन्तविधौ भस्त्रादिशब्दान्तानाम् इति लभ्यते। व्यपदेशिवत्वेन केवलानामपि लभ्यते। कथयति एवञ्च नञ्पूर्वाणां तद्भिन्नपूर्वाणां केवलानां च सिद्धे, एवं खलु। नञ्पूर्वाणामपि इति व्यर्थम् इत्यतः नाम तत्र नञ्पूर्वाणाम् इत्यस्य वैयर्थ्यम् उक्तम्, यतोहि तदन्तविधिना एव तदन्तानामपि ग्रहणं भविष्यति, केवलानामपि च ग्रहणं भविष्यति, एवं खलु। विशेषणं तदन्तस्य संज्ञा स्यात् स्वस्य च रूपस्य, एवं रीत्या यथा अस्माभिः तद्विशेषणं यस्य अन्ते भवति तस्मादपि विधिः भवति, केवलविशेषणरूपमेव तत्र भवति यदि तस्मादपि कश्चन विधिः भवति। तद्वदत्रापि लाभः अर्थः प्राप्यते एव खलु। तदेव अत्र आक्षिप्तम्। एवञ्च नञ्पूर्वाणामपि तद्भिन्नपूर्वाणां केवलानां च, नञ्पूर्वाणां तद्भिन्नपूर्वाणां केवलानां च सिद्धे, नञ्पूर्वाणाम् अपि इति व्यर्थनं। नञ्पूर्वाणाम् इति सूत्रेण वक्तव्यम् इति, अपि इति व्यर्थमित्यतः तदन्तविधिनैव, नाम तस्य तत्र समाधानं कृतं, प्रयोजनमुक्तं। किमुक्तम् इति चेत् तदन्तविधिनैव सिद्धे नञ्पूर्वाणामपि इति स्पष्टार्थम् इत्युक्तम्। तदन्तविधिना एव तत्र अर्थः सिद्धः भवति, यतोहि अङ्गस्य इति आयाति, अङ्गाधिकारे इदं वर्तते, अङ्गं तस्य विशेषणं भवति, तर्हि
पदाङ्गाधिकारे तस्य च तदन्तस्य च वा न वा। भस्त्रादीनामपि ग्रहणं भविष्यति, भस्त्रादयः येषां शब्दानाम् अन्ते वर्तन्ते तेषामपि ग्रहणं भविष्यति एवं खलु। अतः मूले किमुक्तं, तदन्तविधिनैव सिद्धे नैपूर्वाणामपि इति स्पष्टार्थम् इति। स्पष्टार्थं नाम स्पष्टार्थमिदम् उक्तं वस्तुतः इति कथयति। अग्रे कथयति, ननु तदन्तविधिना अग्रे उक्तं, ननु तदन्तविधिना भस्त्रादिशब्दानां नैपूर्वाणाम् अपूर्वाणां च प्राप्तौ नैपूर्वाणामेवेति नियमार्थं नैपूर्वग्रहणम्। तथा सति केवलानां भस्त्रादिशब्दानां ग्रहणव्यावृत्तिः स्यात् एवं खलु। एवमपि यदि चिन्तनं क्रियते तदेव ननु इत्यतः पुनः विचारयामः। तदन्तविधिना भस्त्रादिशब्दानां नैपूर्वाणाम् अनैपूर्वाणां च प्राप्तौ, नैपूर्वाणाम् इति कुतः उक्तमिति चेत् नैपूर्वाणाम् एव इति नियमार्थं नैपूर्वग्रहणं। तथा यदि कुर्मः तर्हि केवलाः भस्त्रादयः शब्दाः वर्तन्ते, ये नैपूर्वाः न वर्तन्ते, भस्त्रादिशब्दानां ग्रहणव्यावृत्तिः नाम तेषां तर्हि ग्रहणं न कर्तव्यं, तेषां व्यावृत्तिः निवृत्तिः स्यात् तर्हि कथयति। तस्मात् नैपूर्वाणाम् इति स्पष्टार्थमेव इति भाष्ये स्पष्टं। नाम एवमपि अत्र प्रयोजनं प्रतिपादयितुं न शक्यते। स्पष्टार्थमेव नैपूर्वाणाम् इत्युक्तमस्ति इत्येव तत्र उक्तं। सम्यक्। अतः भाष्यस्य एव सिद्धान्तम् आनीय अत्र लिखितं तावदेव। ततः ननु भस्त्राशब्दस्य नित्यस्त्रीलिङ्गतया अभाषितपुंसकाच्च इति उत्तरसूत्रेण एव इत्वा विकल्पसिद्धेः भस्त्राग्रहणं व्यर्थमित्यतः अस्माभिः अभाषितपुंसकाच्च इति सूत्रं पठिष्यते। तस्य एकवारम् अर्थः चिन्तनीयः। किं कथ्यते तेन, एतस्माद् विहितस्य आतः स्थाने अतः इद्वा स्यात्। नाम अभाषितपुंसकः यः वर्तते, भाषितपुंसकः कः भवति, भाषितपुंसकस्य पुंवदगालवस्य इति शब्दाधिकारे अस्माभिः गालवमतं पठद्भिः तत्र अस्मिन् विषये विस्तरेण ज्ञातं भाषितपुंसकं किं भवति, अभाषितपुंसकं च किं भवति इति। अतः भाषितपुंसकस्य अस्माकं परिचयः अस्ति। ततः तस्य अर्थः अस्माभिः अग्रे पठिष्यते। किम्, एतस्माद् विहितस्य नाम भाषितपुंसकः नास्ति यः शब्दः, तादृशात् शब्दात् विहितस्य आतः स्थाने यः अत् आगतः भवति, नाम आकारस्य स्थाने यः ह्रस्वत्वेन अकारः आगतः भवति तस्य इद्वा स्यात्, तस्य विकल्पेन इद् भवति, इदादेशो भवति इति भावः। गङ्गका गङ्गिका इति रूपद्वयं साधयिष्यते। तर्हि तदत्र कथयन्नस्ति, पश्यन्तु, पक्षं पुनः शृणुमः। ननु भस्त्राशब्दस्य नित्यस्त्रीलिङ्गतया अभाषितपुंसकाच्च इति उत्तरसूत्रेण एव इत्त्वविकल्पसिद्धेः नाम इत्त्वविकल्पसिद्धिः जायते एव खलु भस्त्राग्रहणं व्यर्थं। भस्त्राग्रहणं तर्हि किमर्थं कर्तव्यम् इत्युच्यते, व्यर्थं खलु इत्यतः व्यर्थं नास्ति, तस्य प्रयोजनमस्ति। किं, भस्त्राग्रहणमुपसर्जनार्थम् इत्यतः अस्माभिः अधुना पठनीयं वर्तते। एतावान् भागः गते पाठे विचारितः। अत्र अन्ते यः पक्षः विचारणीयः आसीत् सः किञ्चित् गतपाठे तथा विस्तरेण नोक्तः, अतः तस्य विस्तरेण प्रतिपादनपूर्वकं स्मरणम् अस्माभिः कृतम्। अयञ्च अस्माकं क्रमे 66तमः पाठः आसीत्। अधुना तावत् अस्माकं क्रमे क्षन्तव्य 86तमः पाठः आसीत्। अधुना तावत् अस्माकं क्रमे स्त्रीप्रत्ययप्रकरणस्य 87तमः पाठः अग्रे आरब्धो भवति। 87तमे अस्मिन् पाठे तदेव भस्त्राग्रहणं किमर्थं सूत्रे कृतं वर्तते इत्येतस्मिन् विषये कश्चन विमर्शः क्रियमाणः वर्तते। मूले उक्तं भस्त्राग्रहणम् उपसर्जनार्थम् इति। नाम भस्त्राशब्दः यत्र उपसर्जनीभूतः भवति, उपसर्जनभूतः भवति वा, तस्मिन् स्थले नाम तत्समये अपि तत्र
तत्र विकल्पेन इत्थं स्यात्। तदर्थं भस्त्राग्रहणं कृतं वर्तते। तद् व्याख्याता कथयति निर्भस्त्रिका इति उपसर्जनत्वे निर्गतः भस्त्रिकायाः अथवा निर्गता भस्त्रिकायाः इति। एतादृशसन्दर्भे भस्त्रिकाशब्दस्य उपसर्जनत्वं भवति, अप्राधान्यं भवति इति भावः। कथयति उपसर्जनत्वे त्रिलिङ्गतया त्रिलिङ्गत्वं भवति। यतोहि अधुना तु अस्य भाषितपुंसकत्वम् अस्ति। निर्भस्त्रिका इति शब्दः निर्भस्त्रिका तत्र वस्तुतः मूलतः निर्भस्त्र इति शब्दः भवति, एवं खलु। तस्य च भाषितपुंसकत्वं भवति, अतः एव कथयति त्रिलिङ्गतया भाषितपुंसकत्वेन तत्र अभाषितपुंसकाच्च इत्यस्य अप्रवृत्तेः इति भावः। नाम अभाषितपुंसकाच्च इति तत्र न प्रवर्तते, नोपतिष्ठते, अतः तस्य प्रवृत्तिः अत्र न भवति इति कारणादेव अत्र तस्य सूत्रस्य प्रवृत्तिः न जायते इति। अतः वस्त्राग्रहणम् अत्र भस्त्राशब्दः यत्र उपसर्जनत्वेनापि समासशक्तिकारणात् उपसर्जनत्वमपि यत्र प्राप्तवत् भवति तत्रापि इत्थविकल्पः भवतु, तदर्थं भस्त्रा इति शब्दस्य ग्रहणं कृतं वर्तते। तच्च अग्रे प्रायः मूले निर्भस्त्रिका निर्भस्त्रका इति उदाहरणम् उपस्थापयिष्यते इति चिन्तयामि। न, मूले तु न दत्तं, व्याख्यात्राय तत्र विमर्शः कृतः वर्तते, अथवा अत्रत्यं मूलं दृष्ट्वैव एवं रीत्या निर्भस्त्रिका निर्भस्त्रका इति रूपद्वयम् अत्र अवगन्तव्यम्। अस्तु, किं कथयति अग्रे? अन्यस्य द्विति, मूले उक्तम् अन्यस्य तु उत्तरसूत्रेण सिद्धं। नाम अनुपसर्जनः यः भस्त्रा इति शब्दः वर्तते, उपसर्जनभूतः यः नास्ति इत्यर्थः, तस्य तु उत्तरसूत्रेण सिद्धं। नाम उत्तरसूत्रं यद् वर्तते तत् किम्? अभाषितपुंसकाच्च तेनैव सिद्धं भवति, तस्य इत्थविकल्पस्तु तेनैव सिद्धः भवति। अतः तत्र तु तदेव भस्त्रिका भस्त्रका इति रूपद्वयं, गङ्गका गङ्गिका इतिवत् भस्त्रका भस्त्रिका इतिवत् सिद्धं भवति। परन्तु गौणे तेन न भवति स्म, यतो गौणे अस्य भाषितपुंसकत्वं भवति, अभाषितपुंसकत्वं न भवति। अतः तत्रापि इत्थं भवतु, तदर्थं तत्रापि इत्थविकल्पः भवतु, तदर्थं भस्त्राशब्दः अस्मिन् सूत्रे पठितः वर्तते इति भावः। सम्यक्। अग्रे तत्र कथयति उपसर्जनात् अन्यस्य, तदेव व्याख्यातम्, उपसर्जनात् अन्यस्य भस्त्राशब्दस्य तु भस्त्रा परमभस्त्रिका भस्त्रिका परमभस्त्रिका इत्यत्र नित्यस्त्रीलिङ्गतया अभाषितपुंसकाच्चेति उत्तरसूत्रेणैव पाक्षिकम् इत्थं सिद्धम्। अतः भस्त्रिका भस्त्रका परमभस्त्रिका परमभस्त्रका इति उभयथापि रूपं तत्र अवगन्तव्यं। यद्यपि एकमेकमेव अत्र व्याख्यात्र प्रदत्तं वर्तते, परन्तु द्वयोरपि तत्र अवगमनं, यतो विकल्पेन इत्थं खलु। अतः कथयति अतः भस्त्रैषाजाज्ञा इत्यत्र भस्त्राग्रहणं तदर्थं न भवति इत्यर्थः। किं अतः भस्त्रैषाज्ञा इत्यत्र भस्त्राग्रहणं तदर्थं न, एवमेव किन्निमित्तं न भवति, तदर्थं नाम किन्निमित्तं न भवति, नाम तत्र अनुपसर्जनभूतः यः भस्त्राशब्दः वर्तते तस्य परमभस्त्रा परमभस्त्रका अथवा भस्त्रिका वा परमभस्त्रिका वा इत्यत्र उभयत्रापि कप्रत्ययात् अपि पूर्वं भस्त्राशब्दः यः वर्तते तस्य भस्त्रा इति शब्दः अथवा भस्त्र इति शब्दः अकारान्ततया मूलतः भवति, यस्मात् टाप् उत्पद्यते, सः उपसर्जनभूतः नास्ति, नाम गौणः नास्ति, परन्तु मुख्यः वर्तते, अनुपसर्जनभूतः वर्तते, प्राधान्यं भवति तस्य अत्र।
तदर्थम् अत्र भस्त्राशब्दः न क्रियते, परन्तु उपसर्जनत्वं यदा अस्य भवति निर्भस्त्रिका इत्यादिषु, तत्रापि इत्थविकल्पार्थम् अत्र भस्त्राशब्दः पठितः वर्तते इति भावः, इति कश्चन सैद्धान्तिकः विषयः एकः अत्र चर्चितः। सम्यक्। अन्येपि केचन शब्दाः सूत्रे वर्तन्ते पठिताः, येषां सैद्धान्तिकी चर्चा अपेक्षिता वर्तते। सम्यक्। तत्र कथयति ननु इत्यतः अनेशक परमैशक अद्वके परमद्वके इत्यत्रापि पाक्षिकम् एतत् इत्थं स्यात् इत्यत आह। एवं खलु? तत्रापि एवं रीत्या पाक्षिकम् इत्थं स्यात्। इत्यतः एषा द्वे इति मूले पश्यन्ति। एषा द्वा एतयोस्तु सपूर्वयोर्नेत्वम्। अग्रे उक्तम् अन्तर्वर्तिनीं विभक्तिम् आश्रित्य असुपः इति प्रतिषेधात् इति। अनेशक परमैशक अद्वके परमद्वके व्याख्यायाः क्रमानुसारं गच्छामि। किं मूले किमुक्तम्? एषा द्वे इति व्याख्यात्र इङ्गितं कृतं खलु, अतः मूले किमुक्तम्? एषा द्वा एतयोः तु सपूर्वयोर्नेत्वं, नाम सपूर्वयोः, पूर्वेण सहितौ सपूर्वौ तयोः सपूर्वयोः इति। अतः पूर्वेण सहिते सपूर्वे एते पदे द्वे इति भावः। सम्यक्। अनयोः तु यदि कोऽपि एतेभ्यः पूर्वं भवति तदा इत्थं न भवति इति। अतः एव अनेशकः परमैशकः इति रूपद्वयमायाति खलु। यतोहि पूर्वं नञ् इति अस्ति एकत्र अनेशकः इत्यत्र, अपरत्र परम इति च वर्तते। सम्यक्। अतः तत्र अनयोः नाम एषा अपि च द्वा, भस्त्रैषा जाज्ञा द्वा इति, एषा अपि च द्वा, अनयोः ग्रहणमपि अत्र विशेष्टस्य कस्यचित् सिद्धान्तस्य कथनाय कृतं वर्तते इति भावः। तत्र कथयति एषा द्वा एतयोस्तु पूर्वपदसहितयोः इदं पाक्षिकम् इत्थं न इत्यर्थः। अस्याः पङ्क्तेः अर्थं सरलीकृत्य कथयन्नस्ति व्याख्याता। नाम अनयोः तु द्वयोः पूर्वपदसहितयोः सपूर्वयोः इत्यस्य कः अर्थः? पूर्वपदसहितयोः पाक्षिकम् इत्थं न भवति, इत्थमेव न भवति। पाक्षिकं वा कीदृशं वा, परमैशक अनेशक इत्यादीनि रूपाणि भवन्ति। अद्वके परमद्वके, यतोहि अत्र पूर्वपदं किञ्चन वर्तते, एषा अपि च द्वि इति शब्दात्। कथयति कुत इत्यत आह, नाम इत्थं न भवति। तत् कुतः? अन्तर्वर्तिनीम् इति। एवं खलु? कथयति मूले पश्यन्तु, अन्तर्वर्तिनीं विभक्तिम् आश्रित्य असुपः इति प्रतिषेधात् इति। सः टाप् सुपः परः न चेत् इति खलु उच्यते। अतः प्रकृतेपि अनेशक परमेशक इत्यादिषु, अद्वके परमद्वके इत्यादिषु अन्तर्वर्तिनी नाम समासस्य अलौकिकविग्रहवेलायां या विभक्तिः अत्र उत्पन्ना भवति तस्याः सुब्लुक् पश्चात् क्रियते, ताम् अन्तर्वर्तिनीं विभक्तिम् आश्रित्य इति भावः। नाम असुपः इति निषेधः प्रवर्तते। नाम सुपः, सः टाप् सुपः परः न चेत् इति खलु उच्यते, तस्य भावः उक्तः। सम्यक्। अतः कथयति इदाप्यसुपः इत्यनुवर्तते, अर्थात् तत्र प्रत्ययस्थात् कात् पूर्वस्यात् इदाप्यसुपः इति तस्यापि अत्र अनुवर्तनं वर्तते। इत्यपि अनुवर्तते, असुपः इत्यपि अनुवर्तते। कथयति इह तु टाप् न सुपः परः इति भावः। इह तु टाप् नैव, इह तु टाप् सुपः परः, सुपः न परः इति न, टाप् सुपः परः इति भावः। इह नाम क्व?
अनेशका परमेशका यतोहि न एषा इति विग्रहः खलु क्रियते परमश्चासौ एषा च इति खलु विग्रहः क्रियते अतः तत्र टापसहिता स्थितिः स्वीकर्तव्या भवति ततः सुबुलुक्तिः भवति तस्य सुबुलुकु भवति अन्यानि च कार्याणि प्रवर्तन्ते अतः अत्र टाप् सुपः परः भवति इति भावः सुबुत्पत्तिः भवति सुब्लोक् लुपा सुब्लोपादिकं कृत्वा ततः पुनः टावत्र विधीयते इति कृत्वा प्रकृते सपूर्वयोः नाम पूर्वपदसहितयोः इत्थं न भवति इति उच्यते एवं खलु येन अत्रैव पूर्वोत्तरपक्षाः केचन वर्तन्ते उपस्थाप्यमानाः तान् एकवारम् अत्र पठामः किम् अत्र उच्यमानं वर्तते इति कथयति ननु तावत्र सुपः परः न भवति क्व अनेशका परमेशका इत्यनयोः द्वयोः रूपसिद्धिः अस्माकं बुद्धौ अस्ति एव खलु तत्र उच्यमानं वर्तते तावत्र सुपः परः न भवति कुतः अस्तु इतः व्याख्यानं वदामि परन्तु यद् मया अधुनैव उक्तं नाम अनयोः शब्दयोः द्वयोः रूपसिद्धिः बुद्धौ अस्ति खलु तत्र अवधानं कर्तव्यं यदि रूपसिद्धिः अनेशका परमेशका अथवा अद्वके परमद्वके इत्येतेषां रूपसिद्धिः बुद्धौ नास्ति तर्हि अग्रिमः विचारः वक्तुं अवगन्तुं न शक्यः एवं खलु न एषका इति भवति खलु अथवा परमेशका इति च भवति खलु तत्र अकचप्रत्ययः भवति अगजन्तं तद्रूपं भवति अतः समस्तपदं यदा निष्पन्नं भवति न एषका इति खलु भवति ततः समस्तपदात् पुनः तत्र सुबुत्पत्तिर्जायते खलु इति तदुच्यमानं वर्तते तत्रैव आदौ उक्तं नाम टापत्र सुपः परः भवति अन्तर्वर्तिनीं विभक्तिम् आश्रित्य इति परन्तु तत्रैव इदानीं पूर्वपक्षः उच्यमानः वर्तते नाम टापत्र सुपः परः न भवति इत्युच्यते टावत्र सुपः परः न भवति इति कथमुच्यते तस्मिन् विषये अधुना अत्र अग्रे उच्यमानं वर्तते ननु टावत्र सुपः परः न भवति तथा हि इति कथयति कथं न भवति चेत् कथयति अग्रे तथा हि एतत् शब्दात् तेः प्राक् अव्ययसर्वनाम्नाम् अकच प्राक्तेः इत्यकचि एवं खलु का स्थितिः जायते एतकद् एवं खलु एतकद् शब्दात् सौ तदोः सस्सावनञ्जयो इति तकारस्य सत्त्वे का स्थितिः लब्धा एतकद् एसकद् सु आदेशप्रत्ययोः इति षत्वे एषकद् सु त्यदाद्यत्वे एषक असु पररूपे एषक सु स्त्रियाम् आदन्तत्वात् टाप् अत्र स्त्रियाम् अदन्तत्वात् टाप् इति वक्तव्यम् एवं खलु एषक सु इति इत्यत्र अदन्तत्वात् अदन्तत्वम् एषक इत्यस्य लब्धं खलु अत्र टाप् एषक आ सवर्णदीर्घे एषकासु हल्ङ्यादिलोपे नाम हल्ङ्याभ्यो दीर्घात्सु स्मृतं हलितेन सोर्लोपः एषका इति रूपम् इति कथयति सम्यक् कथयति ततः न एषका इति विग्रहे पूर्वं मया लाघवेन रूपसिद्धिः उक्ता आसीत् अत्र तु विस्तरेण उच्यमानं वर्तते न एषका इति विग्रहे नञ् तत्पुरुषे कृते न लोपो नयः इति नकारस्य लोपे एवं खलु तस्मान्नुडचित् इति नुट् एतत् सर्वम् अग्रे पठिष्यते नञ् समासप्रकरणे अर्थात् न एषका इत्यत्र न इत्यत्र नकारस्य लोपः भवति किमवशिष्यते अ एषका केन भवति न लोपो नयः इत्यनेन भवति तस्मान्नुडचि इति च तत्र सूत्रमेकम् एतेन सूत्रेण नुडागमः भवति अतः अनुट् एषका नुटः न अवशिष्यते अन एषका अनेषका इति रूपं सम्यक् कथयति तथा परम एषका
परमा एषका इति कर्मधारये परमैषका इति रूपं कथयति। अत्र सौ परे प्रवृत्तत्यदाद्यत्वसिद्धम् अदन्तत्वम् आश्रित्य प्रवृत्तष्टाप् कथं सुपः परः स्यात्। मानव सुपः परत्वम् अस्य टापः न खलु भवति। मानव कथयति न च नैतत्पुरुषे नाम अनेषक इत्यत्र कथयति न च नैतत्पुरुषे सोः सामासिके लुकि सति तत्र सत्त्वत्यदाद्यत्वटावनिवृत्तौ नाम सु इत्यस्य सामासिकः लुक् भवति। ततश्च सामासिकः नाम सो धातु प्रातिपदिकयोः इत्यनेन एवं खलु नैतत्पुरुषे सति सत्त्वटाप् किं किं वदति सत्त्वत्यदाद्यत्वटाप् निवृत्तौ नाम सत्त्वमपि न भवति तदर्थमपि विभक्तिः परतः अपेक्षिता त्यदाद्यत्वमपि न भवति ततः परतः विभक्तिः अपेक्षिता त्यदाद्यत्वमेव नास्ति तर्हि टाप् अपि कुतः यतोहि अदन्तत्वम् आश्रित्य टाप् खलु प्रवर्तते कथयति टाप् निवृत्तौ समासात् पुनः सौ एवं खलु नाम समासः विधीयते ततः पुनः सौ सत्त्वत्यदाद्यत्वटाप्सु कृतेषु नाम समस्तपदात् तत्र सुप्रत्ययः आनीयते तदनन्तरं विभक्तिपरकत्वं लभ्यते अतः तदौ सावनन्त्ययोः इत्यस्यापि त्यदादिनामः इत्यस्यापि टाप् विधायकस्य शास्त्रस्यापि तत्र प्रवृत्तिः भवति। कथयति हल्यादिलोपे अनेषका इति समासात् प्राक् प्रवृत्तात् सुपः परः एव टाप् इति वाच्यम् इति न वक्तव्यम् इति पूर्वपक्षिणा यदुच्यमानमस्ति तत्सर्वं न वक्तव्यम् इति उच्यते। कुतः कथयति सामासिकलुगपेक्षया सामासिकः यः लुक् वर्तते तदपेक्षया हल्यादिलोपस्य एव अन्तरङ्गत्वात् प्रवृत्तेः सामासिकः यः लुग् वर्तते कः सुपोधातु प्रातिपदिकः तदपेक्षया अत्र हल्यादिलोपः यः वर्तते तस्य एव अन्तरङ्गत्वात् आदौ प्रवृत्तिः भवति। सम्यक् ततः किमायातं कथयति ततश्च लुप्तेऽपि सौ सः यदि सुप्रत्ययः यदि लुप्तः प्रत्ययलक्षणसत्त्वेन निमित्तानपायात् प्रत्ययलक्षणत्वं तत्र भवति इति कृत्वा तस्य निमित्तत्वं परतः भवत्येव पूर्वप्रवृत्तसत्त्वत्यदाद्यत्वटापां निवृत्तिर्नास्ति। प्रत्ययलक्षणत्वेन तत्र सुप्रत्ययः भवति एव अतः पूर्वं प्रवृत्तं यद् तदौ ससावनन्त्ययोः त्यदाद्यत्वं त्यदादिनामः अदन्तमाश्रित्य च यः टाप् तेषां च निवृत्तिः तत्र न भवति। कथयति सः च टाप् न सुपः परः इति चेत् अत्र ब्रूमः नाम अत्र सः टाप् सुपः परः एव अस्ति पूर्वपक्षिणा अत्र आक्षिप्तं वर्तते सः च टाप् सुपः परः न सुपः परः इति यदुच्यमानमस्ति इति चेत् तर्हि अत्र उच्यते नाम सिद्धान्तः उच्यते किं तत्र पश्यन्तु अन्तरङ्गानपि विधीन् बहिरङ्गो लुग् बाधते इत्यस्ति। अन्तरङ्गविधयः ये वर्तन्ते अत्र अन्तरङ्गः कः हल्यादिलोपः इत्यनेन विधीयमानः लोपः बहिरङ्गः कः सामासिकः लुक् सः कः समासावस्थायां सुपोधातु प्रातिपदिकयोः इत्यनेन यः भवति तदेव अन्तरङ्गानपि विधीन् बहिरङ्गो लुक् बाधते इति परिभाषया सुपोधातु प्रातिपदिकयोः इति सुब् लुक् विषये अन्तरङ्गोऽपि हल्यादिलोपः न प्रवर्तते इति परिभाषा अस्ति एषा अन्तरङ्गानपि विधीन् बहिरङ्गो लुक् बाधते कथयति अतः राजकुमारी इत्यादौ श्रूयमाणे एव सुपि समासः प्रवर्तते
एवं खलु नाम तत्र सुपि श्रूयमाणे सत्येव तत्र समासः प्रवर्तते इति भावः। कुतः अन्तरङ्गानपि विधीन् बहिरङ्गो लुक् बाधते इति भावः। नाम श्रूयमाणः सुप् नाम तदेव तत्र प्रत्ययलक्षणत्वेन आश्रीयते यः श्रूयमाणे सुपि एव समासः प्रवर्तते एवमेव नाम तत्र सुब् लुकः पूर्वमेव समासः प्रवर्तते इति भावः। राज्ञां कुमारी राजकुमारी राजन आं कुमारी जस् इत्यवस्थायामेव तत्र अलौकिकविग्रहदशायामेव तत्र समासः प्रवृत्तः भवति। कथयति एवञ्च कथयति गोमान् प्रियः यस्य सः गोमत्प्रियः। अत्र गोमत् शब्दात् सोर्लुकालुप्तत्वात् गोमान् प्रियः यस्य सम्यक् कथम् अलौकिकविग्रहः गोमत्सु प्रियसु सोर्लुकालुप्तत्वात् नाम सुप्रत्ययः भवति तस्य लुकालोपः भवति केन सुबोधातु प्रातिपदिकयोः इति कथयति उगिजां सर्वनामस्थाने धातोः इति नुम् उपधादीर्घादिकं न एवं खलु नाम नुम् अपि उपधादीर्घादिकं न भवति इति प्रत्ययोत्तरपदयोश्चेति सूत्रभाष्ये स्थितं नाम इत्यत्र एकं प्रयोजनम् इतोपि दर्शितम् एवं खलु कस्मिन् प्रामाण्यं दर्शितं प्रयोजनं च दर्शितं कस्मिन् बहिरङ्गोऽपि तत्र अन्तरङ्गानपि विधीन् बहिरङ्गो लुक् बाधते इत्येतस्मिन् अग्रे कथयति कृत्तद्धितसमासाश्चेति सु इति प्रौढमनोरमायां परिष्कृतमेतत् नाम तत्र प्रौढमनोरमाग्रन्थे च इदं परिष्कृतं वर्तते। अस्तु अत्र कानिचन तदेव नाम कानिचन प्रयोजनानि च अत्र उक्तानि उद्ग्रन्थस्था च काचित् चर्चा अत्र विहिता। अग्रे कथयति एवञ्च इत्यतः अस्ति मुख्यः विषयः नाम अन्तरङ्गानपि बहिरङ्गो लुक् बाधते इत्युक्तं खलु। कथयति एवञ्च नैसु एतकदसु इति स्थिते नाम इत्यवस्थायां नै तत्पुरुषे कृते नाम नै तत्पुरुषः क्रियते सम्यक् अन्तरङ्गानपि विधीन् बहिरङ्गो लुक् बाधते न्यायेन त्यदाद्यत्वप्रवृत्तेः प्रागेव सामासिकलुकि अनतकद् अनतकद् इति न भवति खलु अनेतकद् इति भवति खलु अत्र न एतस्य ने इति कुर्वन्तु अनेतकद् शब्दात् समासात् पुनः सौ नाम अन्तरङ्गानपि विधीन् बहिरङ्गो लुक् बाधते इत्यस्य फलं किं तदत्र इतः पुनः पठन्तु एवञ्च नैसु एतकदसु इति स्थिते नै तत्पुरुषे कृते अन्तरङ्गानपि विधीन् बहिरङ्गो लुक् बाधते न्यायेन त्यदाद्यत्वप्रवृत्तेः प्राक् नाम त्यदाद्यत्वप्रवृत्तेः पूर्वमेव सामासिकलुकि नाम सुबोधातु प्रातिपदिकविद्यनेन सामासिकः लुक् क्रियते। नैसु एतकदसु इत्यत्र विद्यमानयोः द्वयोः सुपोः सु इत्यनयोः लोपः क्रियते लुक् क्रियते अदर्शनं क्रियते सम्यक् कथयति अनेतकद् शब्दात् समासात् पुनः सु नाम समासः विधीयते समासात् सौ सत्वे त्यदाद्यत्वे पररूपे टापि सवर्णदीर्घे सोर्हल्ङ्यादिलोपे अनेशके इति भवति सम्यक् अनेशका इति रूपं भवति सम्यक् कथयति अत्र सवर्णदीर्घप्रवृत्तेः प्राक् समासात् पूर्वोत्पन्न असुपः परः एव टाप् भवति इति आस्तां तावत् नाम अत्र सवर्णदीर्घप्रवृत्तेः प्राक् क्व सवर्णदीर्घः कयोः मध्ये विहितः अनेशक आ इत्यनयोः सवर्णदीर्घः विहितः खलु कथयति प्राक् समासात् पूर्वोत्पन्न सुपः
परः एव टाप् नाम समासात् पूर्वम् उत्पन्नः यः सुप्, एवं खलु, तस्मात् परः एव टाप् भवति। अतः तादृशे सुपः परतः विद्यमाने टापि इत्वं न भवति इत्यपि खलु योजनीयम् अत्र, वा न वा? इत्वं न भवति इत्यपि योजनीयं खलु, सः अस्ति अत्र विशेषः। यतोहि तदादाय एव खलु अत्र चर्चा कृता वर्तते, तदेव मूले उक्तम्, एषाद्वा एतयोः सपूर्वयोर्नेत्वम् इत्यस्य विषयः, सः विषयः न विस्मर्तव्यः, तस्य इत्वं न भवति। तत्र कारणमुक्तम्, अन्तर्वर्तिनीं विभक्तिम् आश्रित्य, अन्तर्वर्तिनीया विभक्तिः भवति ताम् आश्रित्य असुपः इति प्रतिषेधः, नाम असुपः इत्यपि अत्र सम्बध्यते इति भावः। सम्यक्। एतेषां यदि विकल्पेन इत्थं वक्तव्यं तर्हि परतः यः टाप् अस्ति सः टाप् सुपः परः न चेत् इति इदाप्यसुपः इति अनुवर्तते इत्युक्तं खलु, तस्यापि अत्र अनुवृत्तिः भवति। अतः इदाप्यसुपः, इत आपि असुपः इति त्रीणि पदानि यानि अनुवर्तन्ते तेषाम् अनुवृत्तिवशात् यः अर्थः, यः निषेधः, यः च अर्थः अत्र लब्धः भवति, तत् सर्वं मनसि कृत्यैव अत्र प्रवर्तनीयं भवति इति भावः। सम्यक्। तदेव अत्र एतावता उक्तं यद् विवरणं व्याख्यात्रा, तस्यां व्याख्यायाम् इदमेव अत्र अन्तरङ्गानपि विधीन् बहिरङ्गो रुक् बाधते इति पुरस्कृत्य इदमेव अत्र निर्णेतुम् इष्टं वर्तते, यत् प्रकृते यः टाप् वर्तते सः समासावस्थायां लुप्तः यः सुप् वर्तते ततः परत्वं तस्य टापः वर्तते। अतः कृत्वा एव प्रकृते इत्वं न प्रवर्तते इति भावः। परन्तु एषा अवस्था कदा? सपूर्वत्वं यदा एषा द्वा इत्यनयोः द्वयोः शब्दयोः भवति, नाम सपूर्वपदत्वं, नाम समासगता अवस्था एषा वर्तते, न तु अन्यत्र। अन्यत्र तु एषा एषिका इति रूपं भविष्यत्येव, तदपि स्मर्तव्यं। सम्यक्। अग्रे अद्वके, यतोहि द्वा इति शब्दविषये उक्तं खलु, एषा द्वा एतयोः तु स्वपूर्वयोः नेत्वम्, अथ अद्वके इत्यत्र कथयति, न सु द्वकी सु इत्यस्ति। कथयति नै तत्पुरुषे, द्वकी इति कुतः स्वीकृतमिति चेत् द्वि इत्येतस्मात् द्वि इत्येतस्य अकच् कृतः वर्तते, एवं खलु? अकच् वा अथवा आम् अगजेव किल, अथवा क इति प्रत्ययः, नैव अकच् अकजेव, यतोहि सर्वनामशब्दः खलु अयमपि, कः द्विशब्दः अपि, द्विपर्यन्तानामे वेष्टिः इति उच्यते खलु, नाम तेन वार्तिकेन, नाम सर्वनामशब्दे पठितः वर्तते, यद्यपि द्विपर्यन्तानामे वेष्टिः इत्यस्य तु भिन्नं प्रयोजनं, परन्तु द्विशब्दः अपि तत्र पठितः वर्तते, वा न? अकच् प्रयोजनं भवति, एवं खलु? तदेव कथयति, किम् इति चेत् न सु द्वकी सु, अद्वके इत्यस्य विग्रहः क्रियमाणः वर्तते। तदेव अत्र विग्रहे द्वकी इति उच्यते खलु, तत्र द्वि इत्यस्य अकजागमः, स च टेः प्राक् भवति, द्वि इत्यत्र टी वर्तते, इ इति तस्मात् पूर्वम् अकच आगत्य तिष्ठति, अतः द्वि अक इ द्वकी इति भवति। कति इति स्थिते नै तत्पुरुषे, नै तत्पुरुषसमासो भवति। अन्तरङ्गानपि विधीन् बहिरङ्गो रुक् बाधते इति न्यायेन त्यदाद्यत्वप्रवृत्तेः प्रागेव समासे औङः लुकि कृते, एवं खलु? नाम बहिरङ्गः लुक् आदौ प्रवर्तते समासावस्थायामेव, त्यदादिविधिभ्यः अपि पूर्वं,
सम्यक् कथयति अद्वकि शब्दात् समासात् पुनः औङि तदाद्यत्वे पररूपे त्यदाद्यत्वं क्रियते का स्थितिः जायते नाम औ प्रत्ययः आदौ विधीयते यतोहि नित्यद्विवचनान्तः द्विशब्दः इति कृत्वा अद्वकि औ त्यदाद्यत्वम् अद्वक औ पररूपं पररूपस्य अपेक्षा अस्ति वा पररूपं नापेक्षितमत्र एवं खलु यतोहि अकारात् परतः नास्ति एषः अद्वकि इति एषः तु ककारात् परतः वर्तते अतः पररूपस्य अपेक्षा नास्ति अस्तु त्यदाद्यत्वं कृतं चेत् पर्याप्तम् अद्वक इति आयतं टाप् अद्वक आ अद्वका औङः शीभावे पूर्वं पठितं खलु औङ आपः आबन्तात् परतः विद्यमानस्य औङः शी इति आदेशः भवति रमे इति रूपसाधनवेलायां पठितं खलु किमायातम् अद्वक अद्वका इ आदगुणे अद्वके अद्वके इति भवति इति कथयति अत्रापि समासात् पूर्वोत्पन्नात् औङः परः एव टाप् इति भावः सम्यक् अत्रापि समासात् पूर्वम् उत्पन्नः यः सुप् वर्तते तस्य लुक् खलु विहितः अन्तरङ्गानपि बहिरङ्गो लुग् बाधते इति तदेव तदेव प्रत्ययलक्षणत्वं समाश्रित्य सुपः परः एव अत्र टाप् भवति अतः असुपः इति निषेधः प्रवर्तते इति कृत्वा एव इत्थं न भवति इति भावः अद्विका इति न भवति अद्वके अद्विके इति न भवति अद्वके इत्येव भवति इति भावः एवं परमद्वके इत्यत्रापि मूले परमद्वके इत्युक्तं खलु तत्रापि एवमेव निर्वाह्यम् परमश्चासौ परमश्च एते द्वके च एवं खलु इति तत्रापि एवमेव रीत्या निर्वाह्यं नाम तत्रापि इत्थं न भवति अन्यथा परमद्विके इति अनिष्टं रूपं भवति स्म अतः सैद्धान्तिकः एषः कश्चन विचारः अत्र उक्तः सपूर्वयोः तत्र एषा अपि च द्वा इत्यनयोः इत्थं न भवति तत्र सिद्धान्तः उक्तः मूले लाघवेन उक्तं व्याख्यात्र विस्तरेण उक्तं सम्यक् इदानीम् अग्रे पुनः अत्र कश्चन सिद्धान्तः बहवः सिद्धान्ताः अत्र वर्तन्ते सर्वान् सिद्धान्तान् चर्चयित्वा ततः परमेव युगपत् उदाहरणानि वक्ष्यति तत्र परम निर्भस्त्रिका निर्भस्त्रिका एषका एषिका एतिका एतिके एतिकाः अजका अजिका ज्ञका ज्ञकिका ज्ञिका द्वके द्विके इत्यादीनि सर्वाणि उदाहरणानि अन्ते वदिष्यति परन्तु ये शब्दाः अत्र पठिताः वर्तन्ते तेषां सर्वेषामपि शब्दानां प्रकृते सैद्धान्तिकः विचारः यः कोऽपि सम्भवति सः सर्वोऽपि सैद्धान्तिकः विचारः अत्र कृतः वर्तते इति भावः सम्यक् आं कथयति स्यादेतत् किं स्यात् पश्यामः आदौ समग्रं पक्षं शृणुमः ततः परम् अग्रे किं भवति इति पश्यामः कथयति आत्मा आत्मीय ज्ञातिधनवाची स्वशब्दः खलु स्वशब्दस्य बहवः अर्थाः भवन्ति स्वमज्ञातिधनाख्यायाम् इत्यासूत्रपठनवेलायामपि वयं तत्र श्रुतवन्तः बहून् अर्थान् एवं खलु अतः प्रकृते अपि एवं रीत्या अर्थाः वर्तन्ते
कथयति तत्र ज्ञातौ आत्मनि च पुल्लिङ्गः एव, नाम स्वशब्दः यः वर्तते एषः यदा ज्ञात्यर्थकः प्रयुज्यते अथवा आत्मार्थे च यदा प्रयुज्यते तदा अस्य पुल्लिङ्गत्वमेव व्यवहर्तव्यम् इति उच्यते। कोशप्रामाण्यं च अस्माभिः पूर्वमपि दृष्टम् आसीत्। कथयति आत्मीये तु विशेष्य निघ्नः स्त्रीलिङ्गः, आत्मीयार्थे तु विशेष्य निघ्नत्वं भवति, अतः स्त्रीलिङ्गोऽपि भवति इति भावः। विशेष्य निघ्नता चेत् तदेव एषा स्वा अस्ति, एषः स्वः अस्ति, एतद् स्वं वर्तते, नाम यथा यथा विशेष्यं भविष्यति तद्वत् अस्यापि स्वशब्दस्य लिङ्गं भवति, यल्लिङ्गं यद्वचनम् इति पुरस्कृत्य, परन्तु कस्मिन् अर्थे? आत्मीयार्थे। सम्यक् कथयति धने तु पुंनपुंसकलिङ्गः, धनार्थे तु पुंलिङ्गत्वमपि भवति, नपुंसकलिङ्गत्वमपि भवति। कथयति तत्र कोशप्रामाण्यं ददाति स्वो ज्ञातावात्मनि स्वं त्रिषु आत्मीये स्वो अस्त्रियां धने इति कोशात्, कोशे तथा उच्यते खलु। तर्हि किं ज्ञातम् एतावता? नाम आत्मा आत्मीय ज्ञातिधनवाची भवति स्वशब्दः, ज्ञातौ आत्मनि च पुल्लिङ्गे एव भवति, आत्मीये तु विशेष्य निघ्नः भवति, स्त्रीलिङ्गे अपि भवति इति भावः। धनार्थे तु नपुंसकलिङ्गः च भवति इति कोशप्रामाण्यं पुरस्कृत्य अत्र उपस्थापितः अयं विषयः। अग्रे कथयति यदा तु स्त्रीव्यक्तिविशेषस्य स्वशब्दः संज्ञा तदापि स्त्रीलिङ्गः, नाम स्त्रीव्यक्तिविशेषः वर्तते कश्चन, नाम काचित् स्त्री वर्तते, तदा यः स्वशब्दः प्रयुज्यमानः भवति तदा तु स्त्रीलिङ्गत्वमेव भवति, एवं खलु। यतोहि स्त्रियः कृते सः शब्दः प्रयुज्यमानः वर्तते इति कृत्वा। कथयति तत्र स्वमज्ञाधनाख्यायाम् इत्युक्तेः ज्ञातिधनवाचित्वे सर्वनामत्वं नास्ति, एवं खलु। पूर्वं पठितम् अस्ति सूत्रमस्माभिः। ज्ञातिवाचकत्वं यदा भवति, धनवाचकत्वं च यदा भवति तदा तु सर्वनामत्वं न भवत्येव। सम्यक् कथयति आत्मीयवाचिनः एव सर्वनामता, सापि अनुपसर्जनस्यैव भवति, यतोहि पूर्वमुक्तं खलु समुज्ञोपसर्जनीभूतास्तु सर्वादयः, तदपि स्मर्तव्यम्। तदेव अग्रे कथेन संज्ञोपसर्जनीभूतास्तु सर्वादयः इत्युक्तेरिति स्थितिः, नाम इति पूर्वम् उक्तं वर्तते। सम्यक् कथयति आत्मीयायां वाच्यायां सर्वनामत्वात् अकचि, एवं खलु। टापि अकच यदा विधीयते तदा का स्थितिः? स व अक अ स्वका, एवं खलु। कथयति टापि स्वक आ स्वका प्रत्यस्थात्कात् इति नित्यम् इत्वे, नित्यतया इत्वं प्राप्तं भवति। स्विका इत्येव इष्यते, नित्यतया इत्वं भवतु अतः स्विका इति रूपं भवतु इत्येव इष्यते। अग्रे उच्यते तत्तु न योज्यते, स्विका इत्येव भवतु इति तु न उच्यते। कुतः? भस्त्रीषाजाज्ञा इत्यादिना इत्वविकल्पस्य दुर्वारत्वात्। भस्त्रीषाजाज्ञाद्वा स्वानै पूर्वाणामपि एतेन तत्र इत्वविकल्पः खलु उच्यते, अतः कथं स्विका इत्येव भवेत्, स्वका इत्यपि भवेत् खलु, एवं खलु इति एका समस्या। अग्रे कथयति न च अत्र अकजाकारस्य, नाम अकचः यः अकारः वर्तते तस्य आत्स्थानिकत्वाभावात् न अयम् इत्वविकल्पः इति वाच्यम्। नाम तथा न वक्तव्यं। कुतः? येषाम् अतः इद्वा स्यात् इति विवरणवाक्ये आतः स्थाने इति अनुवृत्तेरदर्शनादित्यतः, नाम अत्र विवरणवाक्यं नाम तत्र सूत्रार्थः इत्यर्थः। विवरणवाक्यं नाम सूत्रार्थः। पूर्वं पश्यन्तु किमुक्तं? येषाम् अतः इद्वा स्यात् इत्युक्तं खलु। इत्येतस्मिन् विवरणवाक्ये नाम सूत्रार्थे आतः स्थाने लब्धः यः अकारः प्रकृत
शब्देषु तस्य अकारस्य इत्थं भवतु इति तु नोक्तम् अस्ति खलु इत्यतः आह अतः आह किम् आह स्वशब्दग्रहणं संज्ञोपसर्जनार्थमिति मूले पश्यन्तु स्वशब्दग्रहणं यत् कृतं वर्तते तस्य ग्रहणं तु अत्र संज्ञोपसर्जनार्थं कृतं वर्तते कोऽर्थः नाम स्वशब्दः यः कृतः वर्तते तस्य सः संज्ञात्वेन यदा प्रयुक्तः भवति तदा इत्थविकल्पः भवतु उपसर्जनार्थः नाम उपसर्जनभूतः च यदा प्रयुक्तः भवति तदा तत्र इत्थविकल्पः भवतु इत्येतदर्थम् एवं खलु अत्र कथयति अग्रे व्याख्याता किं कथयति पश्यामः स्वशब्दस्य सर्वनामत्वाभावात् अकजभावे एवं खलु स्वशब्दः यः भवति तस्य सर्वनामत्वं न भवति कदा कथं संज्ञोपसर्जनीभूतास्तु सर्वा न सर्वा संज्ञोपसर्जनीभूतास्तु न सर्वादयः संज्ञाशब्दः उपसर्जनत्वं संज्ञात्वेन यदा सर्वनामशब्दः प्रयुज्यते तदा उपसर्जनत्वं तस्य भवति समासशक्तिकारणात् यदा तदा तत्र सर्वनामसंज्ञा न भवति सर्वनामसंज्ञा एव यदि नास्ति तर्हि सर्वनामसंज्ञाश्रितः अकजपि न भवति एवं खलु कथयति अकजभावे स्त्रियाण्टापि तर्हि किमायातं स्व आ सौ कृते स्वा इति आयातं खलु सा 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 स्वा सु स्वार्थिककप्रत्यये स्वार्थिकः कप्रत्ययः तु भवितुमर्हति अतः स्वा क सु एवं किल कथयति उक्तरीत्या अन्तरङ्गानपि विधीन् बहिरङ्गलुग्बाधत् इति परिभाषया हल्ङ्यादिलोपं बाधित्वा प्रातिपदिकावयवत्वात् सोर्लुकी सम्यक् यतोहि स्वा एव स्वका एतस्मिन् अर्थे स्वा इति सुबन्तात् स्वार्थिकः कप्रत्ययः एवं खलु अतः एव तत्र या सुबुत्पत्तिः जाता भवति स्वा इति शब्दात् तस्याः खलु अत्र सुबोधातुप्रातिपदिक तस्य सुपः खलु सुबोधातुप्रातिपदिकव्यत्यनेन सुब्लुक् क्रियते अतः किम् आयातं स्वाक इति आयातं केणः इति ह्रस्वे स्वा इत्यत्र यः टाप् अस्ति तस्य टापः ह्रस्वः विधीयते स्वक सम्यक् कप्रत्ययान्तात् पुनश्टापि स्वक इत्यत्र कप्रत्ययहन्ते भवति अतः पुनः टाप् विधीयते स्वका शब्दः सम्यक् अयं तु संज्ञाशब्दविषये उक्तम् उपसर्जनविषये अपि अग्रे कथयन् अस्ति निर्गता स्वस्याः इति विग्रहे निरादयः क्रान्ताद्यर्थे पञ्चम्या इति समासे सुब्लुकी गोस्त्रियोरुपसर्जनस्य इति ह्रस्वे किमायातं निस्व इति लब्धम् निरित्यत्रापि रेफस्य विसर्गः भवति निस्व इति लभ्यते कथयति इति ह्रस्वे टापि निस्व आ सुपि निस्वा सु स्वार्थिके कप्रत्यये निस्वाक सु केणः इति ह्रस्वे निस्वका नैव आमां निस्वाकसु इति आसीत् खलु निस्वकसु पुनश्टापि निस्वकासु तदेव वदति निस्वका शब्दः सम्यक् एवं खलु निस्वका इति शब्दः साध्यते सु इत्यस्य हल्ङ्यादिनां पश्चात् लोपः भवति कथयति एतद्द्वयमेव भस्त्रैषाद्याज्ञा इति स्वशब्दस्य उदाहरणमिति भावः तर्हि अत्र तदेव अत्र विकल्पेन इत्थं खलु इति खलु विवक्षितम् अतः पूर्वं किं साधितं स्वका अपि स्विका अपि तर्हि एवं खलु एवं च निस्वका अपि निस्विका अपि इत्येव खलु उच्यमानं वर्तते आत्मीयायां तु स्वशब्दः न संज्ञाभूतः नाप्युपसर्जनीभूतः इति नोदाहरणमिति भावः इतः आत्मीयायाम् इत्यतः आरभ्य पुनः वयम् अग्रे समन्वयनं करिष्यामः अत्र अन्तःसम्बन्धः महान् अपेक्षितः एकैकोऽपि विषयः जागरूकतया बुद्धौ स्थापनीयः अन्यथा मध्ये सिद्धान्तेषु भ्रान्ताः भवितुम् अर्हामः अस्तु
अद्यतनपाठः अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। एवञ्च स्त्रीप्रत्ययप्रकरणस्य अस्य अस्माकं क्रमे 12 एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।